ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ ಲಕ್ಷ್ಮಿ ತಾಯಿಯ ಎಂಟು ರೂಪಗಳಲ್ಲಿ ಒಬ್ಬರು ಧಾನ್ಯಲಕ್ಷ್ಮಿ ತಾಯಿ ಧಾನ್ಯಲಕ್ಷ್ಮಿ ತಾಯಿ ಆಹಾರವನ್ನು ಕೊಡುತ್ತಾರೆ ಮತ್ತು ಅನ್ನಪೂರ್ಣೇಶ್ವರಿ ತಾಯಿಯೂ ಕೂಡ ಭಕ್ತರಿಗೆ ಆಹಾರವನ್ನು ಕೊಡುತ್ತಾರೆ ಲಕ್ಷ್ಮಿ ತಾಯಿ ಮತ್ತು ಅನ್ನಪೂರ್ಣೆ ತಾಯಿ ಒಂದೇ ತತ್ವದ ಎರಡು ರೂಪ ಅವರಿಬ್ಬರಲ್ಲಿ ಭೇದವಿಲ್ಲ ಈ ವಿಡಿಯೋದಲ್ಲಿ ನಾವು ಶ್ರೀ ಅನ್ನಪೂರ್ಣ ತಾಯಿಯ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ ಈ ಮಂತ್ರವನ್ನು ದಕ್ಷಿಣಾಮೂರ್ತಿ ದೇವರೇ ಹೇಳಿರುವುದು ಮತ್ತು ಈ ಮಂತ್ರ ನಮಗೆ ಶ್ರೀ ಮಹಾತಿಪುರ ಸಿದ್ಧಾಂತದಲ್ಲಿ ಸಿಗುತ್ತದೆ ಈ ಮಂತ್ರದ ಹೆಸರು ಶ್ರೀ ಅನ್ನಪೂರ್ಣ ಮಂತ್ರಸ್ಥವ ಎಂದು ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಸತತವಾಗಿ ಐವತ್ತ ಎಂಟು ದಿನಗಳ ಕಾಲ ಪೂರ್ತಿ ನೂರ ಎಂಟು ಬಾರಿ ಕೇಳಿದ್ರೆ ಅಸೌಖ್ಯ ದೂರವಾಗ್ತದೆ ಅಂದರೆ ಕಷ್ಟಗಳು ದೂರವಾಗುತ್ತವೆ ಎಂದು ಅರ್ಥ ಆಶ್ರಿಯಂ ಅಂದರೆ ಬಡತನ ದೂರವಾಗುತ್ತದೆ ಎಂದು ಮತ್ತು ದುಃಖವು ನಾಶವಾಗುತ್ತದೆ ಅಸೌಖ್ಯ ಬಡತನ ಮತ್ತು ದುಃಖ ಯಾವುದೇ ಸಂಶಯವಿಲ್ಲದೆ ದೂರವಾಗುತ್ತದೆ ಎಂದು ಈ ಮಂತ್ರದಲ್ಲೇ ಹೇಳಲಾಗಿದೆ ಜೊತೆಗೆ ಈ ಮಂತ್ರವು ಬದುಕಿರುವಷ್ಟು ಕಾಲ ಅನ್ನದ ಕೊರತೆ ಬರದೇ ಇರುವ ಹಾಗೆ ನೋಡಿಕೊಳ್ಳುತ್ತದೆ ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ರಾಘವೇಂದ್ರಾರ್ಯದಲ್ಲಿ ಆರ್ಯ ಎಂದರೇನು ಎಂದು ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಏ ಗೌರವಾನ್ವಿತಾ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಜಿ ಎನ್ ಶೆಟ್ಟಿ ಜಿ ಎನ್ ಶೆಟ್ಟಿಯವರೇ ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡ್ಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡ್ವಾ ದೇವಿ ಮೊದಲು ಎಲ್ಲಿ ಪ್ರತ್ಯಕ್ಷರಾದರು ವೃಂದಾವನದಲ್ಲಿ ಬಿ ಉಡುಪಿಯಲ್ಲಿ ಸಿ ಕಾಶಿಯಲ್ಲಿ ಡಿ ಮಥುರೆಯಲ್ಲಿ ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬ ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಶ್ರೀ ಅನ್ನಪೂರ್ಣ ಮಂತ್ರಸ್ತವವನ್ನು ನೂರ ಎಂಟು ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ ಅದಕ್ಕಿಂತ ಮುಂಚೆ ನಮೋ ಅನ್ನಪೂರ್ಣೇಶ್ವರಿ ಮಾತೆ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ಅಸೌಖ್ಯಂ ಅಶ್ರಿ ದುಃಖಂ ಸಂಶಯೋ ನಾತ್ರ ಹುನೇದ್ಯಸ್ತು ನಿಯುತಂ ಮಾನವೋತ್ತಮಃ असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखम् दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यम् अश्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखम् संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यम् श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यम् श्रियं दुःखम् दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यम् अश्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं खं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यम् श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यम् श्रियं दुःखम् दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखम् खं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यम् श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यम् श्रियं दुःखम् संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यम् श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखम् दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखम् दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यम् अश्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखम् दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यम् श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखम् दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यम् अश्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखम् दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यम् अश्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यम् अश्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यम् अश्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखम् दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखम् संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यम् श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यम् श्रियं दुःखम् दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यम् अश्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखम् दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यम् अश्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखम् खं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यम् श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यम् श्रियं दुःखम् संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यम् श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यम् श्रियं दुःखम् दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यम् अश्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखम् दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यम् अश्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखम् दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यम् अश्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखम् संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यम् श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः असौख्यं श्रियं दुःखम् खं संशयो नात्र विद्यते हविष्येण हुनेद्यस्तु नियुतं मानवोत्तमः